मम गाढमग्निवेदाहमेतं मुरुगम् महान समादित्य वर्णन तमसः अरसादो तमेव विदित्वादि प्रतिमेदिनान्यः अन्धा विद्यति यनाय प्रजापति सिरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हर्षस्नुविद्वा विद्वाजो देवेभ्यादपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मन् धनयन्तो देवाग्रे तदुर्वन्नादस्वैवं ब्राह्मणो विद्यादस्य देव असनवसे श्रीजदेलक्ष्मी जवन्यान् बहुरात्रि आश्वी नक्षत्राणि रूपमुद्विनौ व्याधम्मायुष्णन्दिघाणा मुम्बैघाण सर्वलोकम्मैघाण हरे ओम उमासु दिशानो मृगवो न भीमो गणागणः गोवणजर्गणीनां मादङ्ग्रन्दनो निमिकेकवीरः शतकुन्देनायजागमिन्द्रः दङ्ग्रन्दनेन निमिकेण जुनाजुद्गारेण दुशवनेन दुष्णुना तदेन्द्रेण जत्सद्वं जुदो नरैकुस्तेन वृगणा तयुगहस्तैः सनिखङ्गिब्रवशीष्टकुंसृष्टा तैदेन्द्रो गणेन सकुंसृष्टजितोमपाबाहो सर्वयोगधनवा प्रतिहेता विरस्ता बृहस्पते परिधीयारते नरशो आविद्रानपवाजमानः ब्रह्मण्यसेनाः श्रमणोजुदाजन्यस्मदा कवेद्य वितारदानाम फलविन्यासैर्विराः प्रवीरः सर्वान् वाजे सहमानपुरः अभिवीरो अभिसर्वतो जाजेन्द्रमिन्द्ररथमा इष्टगोवितो गोत्रविदं गोविदं वज्रबाहुन् जयन्तमजव प्रमणन्तमोजसायमकुं सजात अनुवीरयतुं सखायो अनुशकुं रवध्वम् अभिगोत्राणि सहसागाहमानो दयो वीरः सदमन्युन्दः दुश्मनः पटना गाढयुतो